प्रकृति पुरुषात्मकं जगत् शून्यं च अहमानन्दानानन्दो अहं विज्ञानाविज्ञाने अहं ब्रह्मा ब्रह्मणि वेदितव्ये अहं पञ्चभूतान्यपञ्चभूतानि अहमखिलं जगत् वेदोऽहम विद्याहम अजाहमनजाहम अधश्चोर्ध्वश्च तिर्यक्षाहम् अहं रुद्रेभिर्वसुभिश्चरामि अहमादित्यैरुतविश्वदेवैः अहं मित्रा वरुणो विभर्म्यहमिन्द्रापि अहम् अश्विनो अहं सौमन्वष्टारभूषणं भगन्तरामि अहं विष्णुगुरुक्रमं ब्रह्माणमुत प्रजापतिं ददामि अहं ददामि द्रविणौ भविष्मते सुप्रावे यजमानाय सुन्वते अहं राष्ट्री संगमनी वसुनाञ्जिगिरुषि प्रथमायज्ञियानाम् अहं सुवेपितरमस्य भूतर्ममयो निरस्वन्तः समुद्रे य एवं वेद स दैवीं सम्पदमाप्नोति ते देवा अब्रुवन् नमो देवै महादेवै शिवायै सततं नमः नमः प्रकृते वज्रायै नियतां प्रणतास्मतां तामहति वर्णान् तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टां दुर्गां देवीं शरणं प्रपद्ये महेसुरानाशैत्यै ते नमः देवीं वाचमदनयन्त देवास्तां विश्वरूपा पशवो वदन्ति सा नो मन्त्रेषं मुञ्जन्नुमाना धेनुर्वागस्मादुपसुष्टतैतु कालरात्रिं ब्रह्मसुतां वैष्णवीं स्कन्दमातरं सरस्वतीं अदितिं दक्षदुहितरं नमामः पावनां शिवां महालक्ष्म्यै च विद्महे सर्वशक्त्यै च धीमहि तन्नो देवी प्रचोदयात् अदितिर्यजनिष्ठदक्षया दुहिता तव तान् देवा अन्वजायन्त भद्रा अमृतभद्रवः कामो योनिः कमला वज्रपाणिर्गुहा हसा मातरिश्वा ब्रह्मिन्द्रः पुनर्गुहा सकला मायया च पुरुषैषा विश्वमातादिविद्योम एषा आत्मशक्तिः एषा विश्वमोहिनी पाशाङ्कुशधनुर्बाणधरा एषा श्रीमहाविद्या य एवं वेद संशोधन्तरति नमस्ते अस्तु भगवती मातरस्मान् पाहि सर्वतः सैषाष्टो वसवः सैषेकादश रुद्राः सैषा द्वादशादित्याः सैषा विश्वे देवा सोमकाः सोमकाश्च सैषा यातुदाना असुरा रक्षांसि पिशाचा यक्षाः सिद्धाः सैषा सत्त्वरजस्तमांसि सैषा ब्रह्म विष्णुरुद्ररूपिणी सैषा प्रजापतीन्द्रमनवः सैषा ग्रहनक्षत्र ज्योतिंषि कलाकाष्ठादिकालरूपिणी तामहं प्रणौमि नित्यं पापापहारिणीं देवीं मुक्तिप्रदायिनीम् अनन्तां विजयां शुद्धां शरण्यां शिवदां शिवं विरधिकारसंयुक्तं विधिहोत्रसमन्वितं हरते तुलसितं देव्या बीजं सर्वार्थसाधकम् एवमेकाक्षरं ब्रह्म यतयः शुद्धचेतसः ध्यायन्ति परमानन्दमया ज्ञानाम्बुराशयः वाग्माया ब्रह्मसुस्तस्मात् षष्ठं वक्रसमर्पितं सूर्यो वामश्रोत्रबिन्दुः संयुक्तष्टात् तृतीयकः नारायणेन संविष्टो वायुश्चादरयुक्ततः विच्छेदवार्णपूर्णस्यान् भवदानन्ददायकः ऋतुपुण्डरीकमध्यस्थां प्रातः सूर्यसमप्रभा पाशाङ्कुशधरां सौम्यां वरदाभयहस्तकां त्रिनेत्रां रक्तवसनां भक्तकामदुगां भजे नमामि त्वां महादेवीं महाभयविनाशिनीं महादुर्गप्रशमनीं
यस्या लक्ष्यं नोपलक्ष्यते तस्मादुच्यते अलक्ष्य यस्या जननं नोपलभ्यते तस्मादुच्यते अजा एकैव सर्वत्र वर्तते तस्मादुच्यते एका एकैव विश्वरूपिणी तस्मादुच्यते नैका अतएवोच्यते अन्येयानन्ता लक्षा चैका नैकेति मंत्राणां मातृका देवी शब्दानां ज्ञानरूपिणी ज्ञानानां चिन्मयातीता शून्यानां शून्यसाक्षिणी यस्या परतरं नास्ति सैषा दुर्गा प्रकीर्तिता तां दुर्गां दुर्गमां देवीं दुराचारविघातिनीं नमामि भवभीतोऽहं संसारार्णवतारिणीम् इदमथर्वशीर्षयोदिते स पञ्चाथर्वशीर्ष जपफलमाप्नोति इदमथर्वशीर्षमज्ञात्वा योऽर्चा स्थापयति शतलक्षं प्रजव्यापी सोऽर्चा सिद्धिं न विन्दति शतमष्टोत्तरं चास्य पुरश्चर्या विधिस्मृतः दशवारं पठेद्दस्तु सद्यः पापैः प्रमुच्यते महादुर्गाणि तरति महादेव्या प्रसादतः सायं धियानो दिवसकृतं पापं नाशयति प्रातः धियानो रात्रिकृतं पापं नाशयति सायं प्रातः प्रयुज्यानो अपापो भवति निशिते तुर्यसन्ध्यायां जप्त्वा वाक्सिद्धिर्भवति नूतनायां प्रतिमायां जप्त्वा देवता सामीप्यं भवति प्राणप्रतिष्ठायां जप्त्वा प्राणानां प्रतिष्ठा भवति